श्रीः श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीरङ्गनाथदिव्यमणिपादुकाभ्यां नमः। श्रीकवितार्किकसिंहास्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे अग्रमणिमालास्तोत्रम्। श्रीरङ्गरामानुजमहादेशिकाय नमः। श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। सन्दस्श्रीरङ्गपृथ्वीचरणत्राणशेखराः जयन्ती भुवनत्राण पदपङ्कजरेणवः। सन्दस्श्रीरङ्गपृथ्वीचरणत्राणशेखराः जयन्ती भुवनत्राण पदपङ्कजरेणवः। वन्दे विष्णुपदासक्तं तं ऋषिं ताञ्जपादुकां यदार्थासडजित्संज्ञामच्चित्तविजयात्ययोः। वन्दे तत्रङ्गनाथस्य मान्यं पादुकयोर्युगम् उन्नतानामवनदिनदानां यत्र चोन्नतिः। भजाम पादुकेयाभ्यां भरतस्याग्रजस्ततः प्रायप्रतिप्रयाणाय प्रास्तानिगमकल्पयत्। प्रशस्ते रामपादाभ्यां पादुके पर्युपास्महे। आनृशंस्यं ययोरासीत् आश्रितेष्वनवग्रहम्। अतीष्टे पादुका सा मे यस्या साकेतवासिभिः। अन्वयव्यतिरेकाभ्याम् अन्वमीयत वैभवम्। भागीन पादुके यस्या विदास्यन् अभिषेचनम्। अभिषेचनिगं पाण्डं चक्रे रामप्रदक्षिणम्। अभिषेकोत्सवात् तस्मात् यस्या निर्यादनोत्सवः। अत्यरिच्यतां वन्दे भव्यं परतदेवताम्। नमस्ते पादुके पुंसां संसारार्णवसेदवे। यदारोगस्य वेदान्ता वन्दि वैतालिका स्वयं। सौरे शृङ्गारश्रेष्ठानां प्रसूतिं पादुकां भजे। यामेष पुङ्क्ते सुदान्तात् पूर्वं पश्चादभिप्रभुः। अक्रदस्ते गमिष्यामि मृत्नन्ति कुशकण्डकान्। इति सीता अभियद्वृद्धिं इयेष प्रणमामि ताम्। सौरे सञ्जारकालेषु पुष्पवृष्टिर्दिवश्च्युता। पर्यवस्यति यत्रैव प्रपद्येतां पदावनीम्। पाण्डुवपद्मनाभस्य पादुका केळिपांसवः। अहल्यादेहनिर्माण पर्याय परमानवः। श्रुतीनां भूषणानां ते सङ्गे रङ्गेन्द्रपादुके। मिदसङ्घर्षसञ्जातं रज किमपि सिञ्जितम्। उदशीषस्ते रङ्गेन्द्र पादावणी बहिर्मणीन्। अन्तर्मणिरवं धृत्वा मन्ये रोमाञ्जिताकृतीन्।
मुखबाहुरुपादिभ्यो वर्णान् सृष्टवदः प्रभोः प्रपद्ये पादुकां रत्नैः व्यक्तवर्णव्यवस्थितिं प्रपद्ये रङ्गनाथस्य पादुकां पद्मरागिणीं पदैर्गणीयतां तस्य पद्मवासामिवापराम् पद्मानां यत्र नित्यानां मुक्तानामीश्वरस्य च प्रत्यक्षं शेषशेषित्वं सा मे सिद्ध्यतु पादुका वन्दे गारुत्मदीं वृत्या मणिस्तोमैश्च पादुकां यया नित्यं तुलस्येव हरितत्वं प्रकाश्यते हरिणा हरिनीलैश्च प्रदीयत्नवतीं सदा अयत्नलभ्य निर्वाणाम् आश्रये मणिपादुकां सौरे शुद्धान्तनारीणां विहारमणिदर्पणं प्रसद्देरिव संस्थानं पदत्राणमुपास्महे कल्याणप्रकृतिं वन्दे भजन्तीं काञ्चनश्रियं पदार्कां पादुकां सौरे पदयेव निवेशितां सृष्टां भूमावनन्देन नित्यं शेषसमाधिना अहं सम्भावयामि त्वाम् आत्मानमिव पादुके प्रपद्ये पादुकारूपं प्रणवस्य कलाद्वयं बोधमिदमिदं यस्मिन् अनन्दस्याभितत्पदम् अनोरणीयसीं विष्णो महतो अभिमहीयसीं प्रपद्ये पादुकां नित्यां तत्पदेनैव संमिताम् उदक्रयन्त्रिकां वन्दे पादुकां यन्निवेशनात् उपर्यभिपदं विष्णो प्रत्यादिष्टप्रसादनं सूचयन्तीं स्वरेकाभि अनालेख्य सरस्वतीम् अलेखनीयसौन्दर्याम् आश्रये सौरिपादुकां कलासु काष्ठामातिष्ठन् भूम्ने सम्बन्धिनामपि पादुकारङ्गधुर्यस्य भरधारात्यतां गता वितौ प्रवृत्ते यद्द्रव्यं गुणसंस्कारनामभिः श्रेयस्साधनमाम्नादं तत्पदत्रं तदास्तु मे प्रतिष्ठां सर्वचित्राणां प्रपद्ये मणिपादुकां विचित्रजगदाधारो विष्णुर्यत्र प्रतिष्ठितः प्रपद्ये पादुकां देवीं परविद्यामिव स्वयं यामर्भयति दीनानां दयमानो जगद्गुरुः उपाख्यातां तदा त्वेन वसिष्ठात्यैर्महर्षिभिः उभायबलयो काष्ठाम् उपासरामपादुकाम् इति श्रीकवितार्किकसिंहाय सर्वतन्त्रस्वतन्त्रस्य श्रीवेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे अग्रमणिमालास्तोत्रं समाप्तं कवितार्किकसिंहाय
கல்யாணகுணசாலினி ஸ்ரீமதே வெங்கடேசாய வேதாந்த குரவே நமக. அடியேன் ராமானுஜதாசன். லோகா சமஸ்தா சுகினோ பவந்து, சர்வே ஜனா சுகினோ பவந்து.